अथ 250 सर्गः। स तस्य वचनम् श्रुत्वा वानरस्य महात्मनः आज्ञापयद्वधम् तस्य रावणः क्रोधमूर्च्छितः। वधे तस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यम् नानुमेने विभीषणः। तम् रक्षोऽधिपतिम् क्रुद्धम् तच्च कार्यमुपस्थितम् विदित्वा चिन्तयामास कार्यम् कार्यविधौ स्थितः। निश्चितार्थस्ततः साम्ना पूज्यम् शत्रुजिदग्रजम् उवाच हितमत्यर्थम् वाक्यम् वाक्यविशारदः। क्षमस्व रोषम् त्यज राक्षसेन्द्र प्रसीद मे वाक्यमिदम् शृणुष्व। वधम् न कुर्वन्ति परावरज्ञा दूतस्य सन्तो वसुधाधिपेन्द्राः। राजन् धर्मविरुद्धम् च लोकवृत्तेश्च गर्हितम् तव चासदृशम् वीरकपेरस्य प्रमापणम्। धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानाम् त्वमेव परमार्थवित्। गृह्यन्ते यदि रोषेण त्वादृशोऽपि विचक्षणाः ततः शास्त्रविपश्चित्त्वम् श्रम एव हि केवलम्। तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्रदुरासदा। युक्तायुक्तम् विनिश्चित्य दूतदण्डो विधीयताम्। विभीषणवचः श्रुत्वा रावणो राक्षसेश्वरः कोपेन महताविष्टो वाक्यमुत्तरमब्रवीत्। न पापानाम् वधे पापम् विद्यते शत्रुसूदना। तस्मादिमम् वधिष्यामि वानरम् पापकारिणम्। अधर्ममूलम् बहुदोषयुक्तमनार्यजुष्टम् वचनम् निशम्य उवाच वाक्यम् परमार्थतत्त्वम् विभीषणो बुद्धिमताम् वरिष्ठः। प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थतत्त्वम् वचनम् शृणुष्व। दूतानवध्याः समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः। असंशयम् शत्रुरयम् प्रवृद्धः कृतम् ह्यनेनाप्रियमप्रमेयम्। न दूतवध्याम् प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः। वैरूप्यमङ्गेषु कशाभिघातो मौण्ड्यम् तथा लक्षणसन्निपातः। एतान् हि दूते प्रवदन्ति दण्डान् वधस्तु दूतस्य न श्रुतोऽस्ति। कथम् च धर्मार्थविनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः। भवद्विदः कोपवशे हि तिष्ठेत् कोपम् न गच्छन्ति हि सत्त्ववन्तः। न धर्मवादेन च लोकवृत्तेन शास्त्रबुद्धिग्रहणेषु वापि विद्येत कश्चित्तव वीरतुल्यस्त्वम् ह्युत्तमः सर्वसुरासुराणाम्। पराक्रमोत्साहमनस्विनाम् च सुरासुराणामपि दुर्जयेन त्वया प्रमेयेण सुरेन्द्रसङ्घाजिताश्च युद्धेष्वसकृन्नरेन्द्राः। इत्थम् विधस्यामरदैत्यशत्रोः शूरस्य वीरस्य तवाजितस्य। कुर्वन्ति वीरा मनसाप्यलीकम् प्राणैर्विमुक्ता न तु भोः पुराते। न चाप्यस्य कपेर्घाते कञ्चित् पश्याम्यहम् गुणम्। तेष्वयम् पात्यताम् दण्डो यैरयम् प्रेषितः कपिः। साधुर्वा यदि वा साधुः परैरेष समर्पितः। ब्रुवन् परार्थम् परवान्न दूतो वधमर्हति। अपि चास्मिन् हते नान्यम् राजन् पश्यामि खेचरम्। इह यः पुनरागच्छेत् परम् पारम् महोदधेः। तस्मान्नास्य वधे यत्तः कार्यः परपुरञ्जय। भवान् सेन्द्रेषु देवेषु यत्नमास्थातुमर्हति। अस्मिन् विनष्टेन हि भूतमन्यम् पश्यामि यस्तौ नरराजपुत्रौ। युद्धाय युद्धप्रियदुर्विनीता बुद्ध्योजयेद्वै भवता विरुद्धौ। पराक्रमोत्साहमनस्विनाम् च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दननैरृतानाम् युद्धाय निर्नाशयितुम् न युक्तम्।
हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शस्त्रभृताम् वरिष्ठाः कोपप्रशस्ताः सुभृताश्च योधाः तदेकदेशेन बलस्य तावत् केचित्तवादेशकृतोऽद्ययान्तु तौ राजपुत्रावुपगृह्य मूढौ परेषु ते भावयितुम् प्रभावम् निशाचराणामधिपोऽनुजस्य विभीषणस्योत्तमवाक्यमिष्टम् जग्राह बुद्ध्यासुरलोकशत्रुर्महाबलो राक्षसराजमुख्यः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 52 सर्गः।